उषः काले दृष्टे भागे क्लेशः अस्ति वा क्वापि? तर्हि पूर्वपठिते भागे यदि सन्देहः नास्ति तर्हि सखी शब्दे प्रवृत्तिः क्रियते। ख्यत्यात् परस्य इति सूत्रम्। खितिशब्दाभ्यां खीतिशब्दाभ्यां कृतगणादेशाभ्यां परस्य नसिंहसो रतः उस्यात्। नसिंहसोश्च इत्यस्ति। कृतयणादेशाभ्यां कृतयणादेशनिर्देशः दीर्घेऽपि प्रवृत्त्यर्थः इति स्वीकृतम्। केवलसखिशब्दे अस्य प्रवृत्तिः पूर्वं दृष्टा। ह्रस्व इकारान्ते सखिशब्दे समासरहिते पतिशब्दे च खितिशब्दत्वं लब्धम्। एवं खलु? तत्र खितिशब्दवति उत्वम् एतेन विहितम्। सख्युः पत्युः इति रूपं पञ्चम्यां षष्ठ्यां च सिद्धम्। एतदेव खलु विवक्षितम्। तदैव इदानीं चिन्त्यते। घिसंज्ञायां सत्यां कुतः अस्य अप्रवृत्तिः खित्यात् परस्य इत्यस्य? गुणस्य विहितत्वात्। गुणेन यणः बाधात् कृतगुणानन्तरं ख्यत्य इति रूपस्य अप्राप्तेः उत्वन्न भवति इति अस्माभिस्तत्र दृष्टम्। एवं खलु? ख्यत्यादिति किम् इति पृष्ट्वा उदाहरणं दत्तम्। तत्रैव इदानीं विचारः। दीर्घेऽपि प्रवर्तते इति एकः विषयः नास्ति। ख्यत्यात् परस्य इति निर्देशस्य प्रयोजनान्तरमस्ति इति एकः विषयः। यथा इदानीमेव उक्तम्, भूपतिशब्दः अस्ति। भूपतिशब्दस्य घिसंज्ञा वर्तते। अतिसखिशब्दस्य अस्माभिर्दृष्टस्य अतिसखिशब्दस्य सखीम् आत्मनः इच्छति इत्यर्थवत्। सखीम् अतिक्रान्तः सखायं तत्र सखीशब्दात् सखा इत्यस्य स्त्रीत्वविवक्षायां ङीषीकृते ततः अतिक्रान्तार्थे समासे कृते योऽयं निष्पन्नः दिनद्वयाद् यः अस्माभिर्दृश्यते अतिसखिशब्दः, तस्य अतिसखिशब्दस्य पञ्चम्यां षष्ठ्यां च अतिसखेः इति रूपं विवक्षितम्। एवं भूपतिशब्दस्य भूपतेः इति रूपं विवक्षितम्। अत्र कस्माद् उत्पन्न भवति इति एकः क्लेशः। तिशब्दत्वमस्ति। घेर्ङिति इति सूत्रं तु अन्यत्र चरितार्थम्। घेर्ङिति इति सूत्रम् अन्यत्र चरितार्थम् हर्यादौ। तर्हि अत्र खकारतकारवत्सु घिसंज्ञकेषु खित्यात् परस्य यणपि भवतु खित्यात् परस्य इत्यपि भवतु इति कश्चन क्लेशः। तद्वारणार्थम् अत्र खित्यात् परस्य इति सूत्रम् कृतयण् निर्देशः यदि सूत्रं खितिपरस्य इति कृतं स्यात्, अर्थात् कितेः परस्य इति सूत्रम्। खिच तिच इति वर्तते, एवं खलु? खिश्च तिश्च इति वा यण् न क्रियते, खितीपरस्य इति वा क्रियते। अस्मिन् क्रियमाणे खकारादुत्तरवर्ति इकारस्य यण् क्रियते वा न क्रियते तन्न चिन्त्यते। खि ति इत्यस्मिन् सति अकारस्य उत्वं भवति इति विचारः सिद्धः। एवं खलु? इत्येव सिद्धम्। एवं क्रियते चेत् इदानीं भूपतिशब्दे, मतिशब्दे, सखिशब्दे सर्वत्र अस्य सूत्रस्य प्रवृत्तिः प्राप्नोति। तद्वारयितुमेव किं कृतवन्तः? ख्यत्यात् इति यण् सहितनिर्देशं कृतवन्तः। अतः भूपतेः अतिसखेः इति रूपं सिद्ध्यति। तस्मात् अयं कृतयण् निर्देशः किमर्थः? भूपति अतिसख्यादौ
उत्ववारणार्थः इति एकः विषयः। एवं न अत्र कृतयण् निर्देशः किमर्थः दीर्घेऽपि प्रवृत्त्यर्थः। केवल ह्रस्वेन दीर्घार्थः अयं कृतयण् निर्देशः, अन्यथा खिति इति वदेत्। विकृतनिर्देशस्य सामर्थ्यात्, यतोहि ह्रस्व इकारस्य यणि अपि ख्य, दीर्घ इकारस्य यण्यपि ख्य, अतः कृतयण् निर्देशः एतदर्थः दीर्घे ह्रस्वे च अस्य प्रवृत्तिः यथा स्यात् इति अपरः विचारः। इत्येवम् अत्र इदानीं विरोधः प्राप्नोति। दीक्षिताः किम् अभिप्रेतवन्तः पूर्वं? मूले तु लिखितमेतैः किं विकृतनिर्देशात् कृतयण् निर्देशात् दीर्घयोरपि, अतः कितिशब्दाभ्यां खीतीशब्दाभ्याम् इत्येव वृत्तिर्लिखिता, एवं खलु? परन्तु अत्र इदानीं तत्र सन्देहम् उत्पाद्य तस्य खण्डनं करोति। एतदर्थं कृतयणादेशनिर्देशः इति भावः। एतदर्थं नाम दीर्घेऽपि प्रवृत्त्यर्थं कृतयण् निर्देशः इति भावः। ननु अतिसखेः भूपतेः इति गुणविषये, अतिसखेः भूपतेः इत्येतद् गुणविषये व्यावर्तयितुं यणानिर्देशः इति चेत् अत्र गुणविषये उत्वन्न भवेत्, अन्यथा नसिंहसोश्च इति पूर्वरूपं बाधित्वा उत्वं स्यात्, गुणानन्तरमपि उत्वं स्यात्। गुणस्तु केवलं प्रकृतेर्भवति, गुणस्तु केवलं प्रकृतेर्भवति। नसिंहसोः अकारस्तु इदानीमप्यस्ति। नसिंहसोरकारः नसिंहसोश्च इति सूत्रप्रवृत्तिपर्यन्तमपि उपलभ्यते। ततः परं खलु पूर्वरूपं कितिशब्दः विकारानन्तरं तत्रापि न लभ्यते, यणनन्तरमपि न लभ्यते। यणनन्तरमपि इकारो न लभ्यते, गुणानन्तरमपि इकारो न लभ्यते। उभयोः साजात्यम्। एकं वा यणः पूर्वम् अकारे कार्यं करणीयं, तथा च सखि उस् इति कृत्वा यण् कर्तव्यः। तथा यदि क्रियते तर्हि भूपतिशब्देपि भूपति नस् इत्यवस्थायामेव उस् कर्तुं शक्यः। इत्येवं विधचिन्तया किमिच्छति सः, अत्र गुणवारणार्थं कृत यण् निर्देशः अयम् इति। कृतगुणादेशः इत्युक्ते सत्यं खेतेः परस्य, तथा सति सखिशब्दे न भवितुमर्हति। घिसंज्ञायाः अभावात्, पतिशब्दे च घिसंज्ञायाः अभावात् यत्र इष्टं तत्रैव प्रवृत्तिर्न प्राप्नोति कृतगुणनिर्देशश्चेत्। अतः विकारनिर्देशः योऽयम्, अकारस्तु उच्चारणार्थः, ख्यत्य इत्येव विवक्षितम्। तर्हि कृतयण् निर्देशः किमर्थः? गुणे सति उत्वस्य बाधनार्थः इत्युच्यते। तस्मात् एकत्र चरितार्थः जातः। क्व चरितार्थः? गुणे सति उत्वन्न भवेत् इत्येतदर्थं कृतयण् निर्देशः चरितार्थः। एकवारं चारितार्थ्यं लब्धं चेत् पुनस्तस्य सामर्थ्यं भवितुं नार्हति, एवं खलु? आदेशप्रत्ययोः इत्यत्र चिन्तितम्। आदेशावयवः इति स्वीक्रियमाणे तिस्रः इत्यत्र दोषः इति दृष्ट्वा नास्ति सकारोच्चारणसामर्थ्यादेव षत्वन्न भवति इति पृष्टे नरपर इत्यादि सूत्रेण तिस्रः इति उदाहरणे सकारः तथैव भवति, निषेधात् तस्य षत्वं न भवति। एवञ्च सकारनिर्देशश्च प्रयोजनं तिस्रः इति रूपे, अन्यत्र तु षकारः भवितुमर्हति इत्येवं दोषः प्राप्नोति। अतः किं कुर्मः? आदेशावयवः इति वैयधिकरण्येन अन्वयः न,
आदेशः यः सः इति सामानाधिकरण्येन अन्वयः इति व्याख्यानं वयं दृष्टवन्तः आदेशप्रत्ययोः इत्यत्र। एवं खलु? तर्हि एकत्र तत् सकारस्य श्रवणेन चरितार्थः सः उपदेशः, अन्यत्र शकारो न भवति इत्येतद् वक्तुं समर्थः न भवति। एवमत्रापि भूपतेः अतिसखेः इत्यादि गुणविषये उत्वन्न भवतीति वक्तुं कृतयण्निर्देशः चरितार्थः, सः दीर्घेऽपि प्रवृत्तिर्भवति इति वक्तुं समर्थः न भवति इति शङ्कितुः प्रश्नः। अस्तु एवम् इति चेत् अस्तु एवं, तथापि दीर्घे प्रवृत्तेः दुर्वारत्वात्, दीर्घे प्रवृत्तेः दुर्वारत्वात्। कथं दुर्वारत्वम्? भवता अकारादिक्रमेण रूपसिद्धिरारब्धा इति कृत्वा प्रथमं किं लब्धं? ह्रस्व इकारः लब्धः। तथैव रूपसिद्धिक्रमः आदर्तव्यः इत्यस्ति वा? एवं तु नास्ति। मया दीर्घ इकारस्यैव प्रथमं पठनम् आरभ्यते। तस्मिन् प्रसङ्गे ख्यत्यात् परस्य इत्यस्य सूत्रस्य प्रवृत्तिः दीर्घे एव प्रथमं भवति। न बुध्यते ह्रस्वः अस्ति वा दीर्घो वा सूत्रे इति तु न बुध्यते। तर्हि सूत्रं चरितार्थं कुत्र? दीर्घे। ह्रस्वे न प्रवर्तते इति वक्तुं शक्येत। ह्रस्वे चरितार्थं दीर्घे न प्रवर्तते इति, दीर्घे चरितार्थं ह्रस्वे न प्रवर्तते, एवं वक्तुं किमपि गमकं नास्ति, विनिगमकं किञ्चिन् नास्ति। अतः किं वदति? उभयत्रापि प्रवृत्तिः भवत्येव इति वदति। यदि प्रथमम् एकत्र चरितार्थमिति दर्शयितुं शक्येत, इदमेव प्रथमम् इति, तर्हि तु शक्यते स्म अपरस्मिन् अप्रवृत्तिः इति। इदानीं गमकं किञ्चिन् नास्ति, अतः उभयत्र प्रवृत्तिः अभ्युपेया इति। किं लिखितमतः? तथापि दीर्घे प्रवृत्तेः दुर्वारत्वात् न हि ह्रस्वेषु भाव्यं न दीर्घेषु इत्यत्र प्रमाणमस्ति। न हि प्रमाणमस्ति, प्रमाणस्य अभावः उक्तः। सौत्रस्य विकृतनिर्देशस्य अव्याप्त्यतिव्याप्ति उभयवारकत्वेन अन्यं हेतुं दर्शयति। विकृतनिर्देशः केवलम् अव्याप्तिवारणार्थः एव, अतिव्याप्तिवारणार्थः एव इत्येवं नियमः कर्तुं न शक्यते। उभयार्थमपि आदर्तव्यत्वेन सौत्रस्य विकृतनिर्देशस्य, ख्यत्य इति निर्देशस्य अव्याप्त्यतिव्याप्ति उभयवारकत्वेन किमस्ति अग्रे? तत्सारवत्वलाभेन तथैव औचित्यात् भाष्यारूढत्वाच्च द्वितीयः हेतुः। तथैव औचित्यात् इति प्रथमः, भाष्यानुग्रहोऽप्यस्ति अत्र इति द्वितीयः हेतुः। तस्मात् उभयत्र प्रवर्तते इति चिन्ता कृता। शब्दरत्नकृत अस्य उपोद्बलनं करोति। किं लिखति? कृतयणा इति, अन्यथा खितेः परस्य इत्येव वदेत् इति भावः। ह्रस्व इकारे एव प्रवृत्तिः विवक्षिता, तद्हि ह्रस्व इकारमेव वदेत्, खितेः परस्य इति। गुणविषये इति। कथं गुणविषये प्रवृत्तिः आदौ? गुणस्य इदानीम् अन्तरङ्गबहिरङ्गभावः कश्चन अत्र दर्श्यते। अन्तरङ्गबहिरङ्गभावः गुणस्य कृते किं निमित्तं? गुणः केन विधीयते? घेर्निति। घेर्निति इत्यस्य किं निमित्तं? घिसंज्ञका प्रकृतिः ङित् प्रत्ययश्च। तर्हि कृत्स्नः प्रत्ययः निमित्तं, कृत्स्नः प्रत्ययः पूर्णः प्रत्ययः निमित्तं। यणर्थं किं निमित्तं? अकारमात्रं निमित्तं। ङस् इत्यत्र यणर्थम्, उत्वार्थं न। यणर्थं तु किं निमित्तं? अकारमात्रं निमित्तं। तर्हि भूपतिशब्दे इदानीं भूपति अस् इत्यवस्थायाम् अन्तरङ्गत्वादेव यण् प्राप्तः। अन्तरङ्गत्वात् केवलम् अकारं निमित्तीकृत्य यण् प्रवर्तते। ङसं पूर्णमवलम्ब्य प्रवर्तते गुणः।
तर्हि अन्तरङ्गत्वात् यण् प्राप्तः तद् बाधनार्थमेव किं कृतमत्र खेत्यात् परस्य इति कृतयण् निर्देशः कृतः इति तद् तादृशं वदति। तेन किं विवक्षितं? घिसंज्ञकविषये अस्य सूत्रस्य अप्रवृत्तिः साध्यते। घिस अन्तरङ्गत्वाद् यण् प्राप्तः यण् भवति चेत् उत्तममपि स्यात्, परन्तु कृतयन्निर्देशस्य तावत्पर्यन्तं सामर्थ्यम् इदानीं तद् विवृणोति। कथं? प्रकृतिप्रत्ययापेक्षगुणापेक्षया तदवयवमात्र अपेक्षस्य अन्तरङ्गत्वेन, एवं खलु? प्रकृतिं प्रत्ययम् उभयमाश्रित्य प्रवर्तते गुणः। यणर्थं तु इकारः अलम्, पुरतः अकारश्च अलम्। तर्हि वर्णद्वयमेव अपेक्ष्य प्रवर्तते यण्। अतः प्रकृतिप्रत्ययापेक्षगुणापेक्षया अवयवमात्रापेक्षस्य अन्तरङ्गत्वेन ततः पूर्वं प्रवृत्तिः स्यादिति भावः। अतः गुणादपि पूर्वं कस्य प्रवृत्तिः स्यात्? यणः प्रवृत्तिः स्यात्। अतः तद् बाधनार्थमेव कृतयण् निर्देशः अत्र इति पर्यन्तं कल्प्यते। दुर्वारत्वादिति तदर्थं कृतस्य अन्यसंग्राहकत्वेपि बाधकाभावादिति भावः। यथा व्रीह्यर्थं कुल्यः निर्मीयन्ते, व्रीहि अभिवृद्ध्यर्थं जलप्रवाहो भवतु इति कृत्वा कुल्लीनिर्माणं क्रियते। प्रवृत्तासु वारिषु किं क्रियते? मुखप्रक्षालनमपि क्रियते, सन्ध्याकरणमपि क्रियते, अर्घ्यादिकमपि दीयते। परन्तु कुल्ली किमर्थं निर्मिता? सन्ध्यार्थं वा? एवं तु नास्ति। तर्हि एकार्थं कृतम्, अन्यत्र फलं न जनयति इति तु नास्ति। अतः भवदुक्तप्रकारेण यदि भूपतेः अतिसखेरित्येतद् वारणार्थमेव कृतम् इति स्वीकुर्मः, अथापि दीर्घ ईकारे तिशब्दे खिशब्दे च न प्रवर्तते इति तु वक्तुं न शक्यते। अन्यार्थं कृतम् अन्यार्थमपि भवितुमर्हति। अर्थात् यत्प्रयोजनार्थं कृतं तत् त्यक्त्वा उच्यते चेत् तद्दुष्टं भवति स्म। इदानीं तु तत् त्यक्त्वा अस्माभिर्न उच्यते, तदर्थमपि अन्यार्थमपि इति अस्माभिर्योजितं, तस्मात् दोषो नास्ति इति योजितवान्। तदर्थं कृतस्य अन्यसंग्राहकत्वेपि बाधकाभावादिति भावः। विकृतनिर्देशस्येति यकारान्तानुकरणनिर्देशस्य इत्यर्थः। ख्य त्य इति निर्देशस्य इत्यर्थः। अकारस्तु उच्चारणार्थः इति भावः। एवं किमस्ति अग्रे? साधारणमिति। पूर्वं पठितं वा साधारणमिति? न। ह्रस्वदीर्घसाधारणम् इत्यर्थः। अस्तु, इदानीं तत्र सख्युः सुख्युः इत्यादिकं कौमुद्याम् उदाहरणमस्ति, बहूदाहरणमस्ति। तत्र केचित् दीर्घेपि इति वाक्यमस्ति खलु अस्माकम् इदानीं सखिशब्दे दीर्घेपि प्रवर्तते इति अस्ति। ते किं कुर्वन्ति? दीर्घे वा प्रवर्तते इति व्याख्यानं कुर्वन्ति। दीर्घेपि इति न, दीर्घे वा प्रवर्तते। वा प्रवर्तते इत्युक्ते खेत्यात् परस्य इत्येतद् विकल्पेन प्रवर्तते। यदि विकल्पेन प्रवर्तते तर्हि सख्यः इति एकम्, अपरं सख्युः। एवं रूपद्वयमिच्छन्ति ते। विकल्पेन प्रवर्तते इत्युक्ते यण् तु भवति, यणनन्तरम् उत्वं विकल्पेन, खेत्यात् परस्य इत्येतद् विकल्पेन। तर्हि तदादाय केचिदेवं व्याख्यान्ति रूपद्वयं भवति। ते पुनस्तावदेव उक्त्वा न स्थगितवन्तः, अन्यानपि श्लोकान् उदाहृत्य स्वमतस्य उपोद्बलनं कर्तुम् ईहन्ते। अतः तान् श्लोकान् विलिख्य तस्य खण्डनं करोति। यत्तु प्राच वेति केचित् इत्युक्त्वा सख्युः इत्याद्युक्तम्। यत्तु प्राच सख्युः इत्याद्युक्तं। सख्युः अनन्तरं सख्यः, सख्युः सख्यः
द्वितीयं रूपम् उत्वं विकल्पेन खलु वेति केचित् इत्युक्त्वा सख्यः इत्याद्युक्तम् यच्च तद्व्याख्यातृभिः उभयमप्येतद् भाष्ये स्थितमित्युक्तम् भाष्ये उभयमप्यस्तीत्युक्तम् तदस्ति वा न वा इति विचारणीयम् अस्तीत्युक्तम् उक्त्वा च अग्रे यच्च अत्र उपष्टम्भार्थं प्रसादकृता श्लोकाः संग्रहीताः सख्युः पत्युः प्रसिद्धे यत् ख्यत्यादित्याः पाणिनिः एवं खलु सख्युः पत्युः प्रसिद्ध्यै ख्यत्यादिति विकृतनिर्देशम् अकरोत् पाणिनिः साधारणं तन्मन्वानाः सुख्युः सुत्युः सुखीः सुतीः एवं तत्र दीक्षितैरेव एतान्युदाहरणानि अग्रे दर्शितानि सुखीशब्दः सुतिशब्दः च अग्रे दर्शितः तान्यपि अत्र तत्साधारणं सर्वत्र प्रवृत्तिमर्हति इति विचिन्त्य ह्रस्वखिशब्दे तु दोषः ह्रस्वे तु घिसंज्ञा अस्ति दीर्घे तु घिसंज्ञा नास्ति तर्हि घिसंज्ञा यत्र नास्ति तद्विषये एतस्य प्रवृत्तिः भवितुमर्हति इति साधारणं तत् सखिपतिशब्दार्थं न यत्र यत्र खिशब्दो लभ्यते यत्र यत्र तिशब्दो अस्ति कृतयञ्च तत्र सर्वत्र इदं कार्यम् इति मन्वानाः किं कुर्वन्ति सुख्युः सुत्युः इत्यपि उदाहरणं यच्छन्ति कस्य सुखीः इत्यस्य सुतीः इत्यस्य तदुदाहरणम् एवं न साधारणं मन्वानः इत्युक्ते अन्यत्र अप्रवृत्तिरिष्टा इति न सुखीयति सुतीयत्योः एवं खलु सुखीयति सुतीयति किं सुखी सुती एतयोः आत्मना इच्छति इत्यस्मिन् अर्थे धातुत्वं सम्पाद्य सुखीयति सुतीयत्योः यौ क्विबन्तौ तयोर्विदुः यौ क्विबन्तौ तयोर्विदुः निष्ठादेशस्य पूर्वत्रासिद्धत्वात् लून्युरादिकम् एतदप्यस्ति लूति इति वर्तते तत्र तकार निष्ठातकारस्य नकारः जातः तस्य असिद्धत्वमादाय लून्युः इत्यपि रूपं भवति इति मूले एव लिखितमस्ति तस्यैव अयं संग्रहः सुख्य इत्यादि साध्वे तत् उभयं भाष्य गौरवात् अन्तिमवाक्यं किमस्ति सुख्यः सुख्युः न सुख्यः इत्यादि साधु एतत् उभयम् उभयमेतत् साधु भाष्य गौरवात् तस्य विवरणम् अग्रे अस्ति इति विचारचिन्तामणिस्थ श्लोकं श्लोकोपन्यसनं कृतं केन प्रासादकृता कृतं तदेतत् सकलं भाष्यकय्यटाप अपर्यालोचन मूलकम् इति कृतबुद्धयः एव विदां कुर्वन्तु एतत् सर्वं भाष्यकय्यट विरुद्धमिति विदां कुर्वन्तु इत्यर्थः तस्य विवरणं शब्दरत्नकारः करोति किमेतत् विदां कुर्वन्तु किं भवन्तः इत्युक्तं किं सुधियः इष्टं सख्यः इति नेष्टं तस्य श्लोकलेखकस्य आशयः सः उभयमिष्टमिति सः विकल्पं खलु इच्छति ख्यत्यात् इत्येतस्य दीर्घे वा प्रवृत्तिमिच्छति वा प्रवृत्तिपक्षे उभयमिच्छति इति तेन इच्छामीति तेन व्याख्यातं तद् भाष्य अपर्यालोचनया उक्तम् इति भवन्तः अवगच्छन्तु सुधियः इति मनोरमाकारेण उक्तं तत् किमर्थं तथा इति शब्दरत्नकारः विवरणं करोति सर्वस्य अस्ति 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 साधारणमिति एवं खलु तदेव साधारणमिति ह्रस्वदीर्घसाधारणमित्यर्थः विदां कुर्वन्तु इति भाष्ये अस्य अर्थस्य
अस्पृष्टत्वादिति भावः। भाष्ये अर्थात विकल्पः भवति रूपद्वयम् इत्ययं विचारः भाष्ये क्वापि नैव कृतः, परन्तु सः किं वदति, भाष्यप्रामाण्यादिदमस्ति इति वदति। भाष्ये यस्य विचारः एव न कृतः तत्र भाष्यं कथं प्रमाणं भवितुमर्हति। अग्रे अन्तिमा पङ्क्तिर्वा? अन्तिमा पङ्क्तिः। पूर्वं तु यदस्ति तद् दीक्षितैः मूले एव तत्र निरूपणं कृतं। मूले एव एतस्य परममूले कौमुद्यामेव प्रथमश्लोकभागस्य विवरणं कृतम्। अन्तिमपङ्क्तेरेव अत्र विवरणं क्रियमाणं। भाष्यगौरवादित्यत्र स एव प्रष्टव्यः। साध्वेतदुभयं भाष्यगौरवात् न गृह्यते। किं वक्तुमिच्छति इति। भाष्यस्य गौरवादिति वा भाष्यस्य गुरुतरफलप्रापकत्वात् इति वा। भाष्यं कदाचित् गौरवग्रस्तमिति वक्तुं न शक्नुमः, दोषयुक्तमिति व्याख्यातुं तु न शक्नुमः। भाष्यगौरवादित्यनेन भाष्यस्य गुरुफलप्रापकत्वात्, गुरु इत्यनेन बृहदधिकम् अधिकफलप्रापकत्वेन इत्येवं व्याख्यानं कृत्वा रूपद्वयम् अधिकं फलं भवति खलु तदानीम्। एकं रूपं चेत् न्यूनं फलं, रूपद्वये सति गुरुभूतं फलं, तस्मात् भाष्यगौरवादिति व्याख्यानं स्यात्। अग्रे शुष्कीयः इति किमारभ्यते? शुष्कीयतेः क्विप्, शुष्कीः एवं वा? शुष्कीयौ शुष्कीयः। किं कृतमत्र? इयं कृतः। कुत्र? एवं आश्रित्य। एवं शुष्कीयः इति यत्तु शुष्क्युः पक्व्युः शुष्क्यः पक्व्यः उदाजह्रुः। एवं खलु? ते एव ये इतः पूर्वं किं वदन्ति स्म? वा इति वदन्ति स्म। इतः परं तैः किं कृतं? खितिशब्दाभावेपि उत्वं कृत्वा एव व्याख्यातम्। इयं न कृतः। धातुत्वमस्ति, धात्ववयवसंयोगपूर्वत्वा संयोगे संयोगपूर्वत्वाभावे यण् इति दृष्टं। ततः धात्ववयवसंयोगः यद्यस्ति तर्हि तु किं भवेत्? यङा एव भवितव्यम्। अत्र तु इदानीं शुष्कीयते इत्यस्य शुष्की इति रूपम्। अत्र तु तर्हि धात्ववयवसंयोगः अस्ति। संयोगवत्वाद् अनेकाच्त्वेपि किन्न भवति? यण् तु भवितुं नार्हति। अतः दीक्षितेन्द्रेण शुष्कीयः इति दत्तम्। एतैः किं व्याख्यायते? शुष्क्यु किं? यत्तु शुष्क्युः पक्व्युः शुष्क्यः पक्व्यः इति उदाजह्रुः भाष्ये स्थितमिति च उपसंजह्रुः तदतिरभसा। यतोहि नात्र उत्वस्य कारणमस्ति, खितिशब्दावेव नस्तः। सर्वापवादत्वेन यण् इयं च प्राप्नोति। तत्र संयोगपूर्वत्वात् यणभावः इयं च कर्तव्यः अस्ति। तत्सर्वं त्यक्त्वा ख्यत्यात् परस्य इत्यस्य अर्धसंयोजनेन उत्वसहितं रूपं यदेतैर्व्याख्यातं तदतिरभसात्। अतः अस्ति अतिरभसात् इत्येव। ख्यत्यात् परस्य इत्येतत् न कृतं। संयोगपूर्वत्वेन यणः दुर्लभत्वादिति भावः इत्येव अतः लिखितम्। तकार एव अस्ति, असिद्धत्वम् असिद्धत्वात् तकारो अस्ति इति। यथा इतः पूर्वं लूनि किं
लूति इत्यत्र असिद्धत्वात् यथा स्वीकृतं तिशब्दत्वमस्ति इति कृत्वा तद्वत् यकारोप्यस्ति हाँ हाँ उभयत्र तकारमेव स्वीकृत्य वदति परन्तु तत्र यणः संभावना एव नास्ति धात्ववयवत्वात् इकोर्णचि इति यणस्तु बाधो अस्ति यङ एरनेकाचो इति कर्तुं संयोगपूर्वत्वमस्ति तस्मात् यणः संभावनायाः अभावेन उत्वकरणं दुष्टम् अतः तदतिरभसात् इत्युक्तम् संयोगपूर्वकत्वेन यणः दुर्लभत्वादिति भावः अनन्तरं इयं यतः लोपस्य आभीयासिद्धत्वं तु न व्याश्रयत्वात् अर्थात् अत्र इयङि कर्तव्ये योऽयं लोपः कृतः पूर्वं तस्य असिद्धत्वं परिकल्प्यते रूपसिद्धिः का अस्ति तस्य शुष्कीयः इत्यस्मात् प्राक् शुष्कीयतेः क्विप् क्विपरतः अकारस्य लोपः अतो लोपः ततः परं यकारस्य लोपः शुष्की इति निष्पन्नमस्ति क्यचः अनयोर्लोपः तर्हि अत्र किं पृच्छति अकारस्य अतः लोपस्य आभीयासिद्धत्वेन पूर्वं यथा ह्यः पाठे यथा आगतं तद्वदेव तत्र तु क्विपन्निमित्तीकृत्य एकं कार्यं विभक्तिप्रत्ययन्निमित्तीकृत्य अपरं कार्यमिति कृत्वा व्याश्रयत्वं ह्यः यथा उक्तं समानरीत्या अद्यापि उत्तरं तदेव अतः तथा शंका न करणीया यतोहि क्विपन्निमित्तीकृत्य अतो लोपः इयं तावत् अजादिप्रत्ययन्निमित्तीकृत्य अतः व्याश्रयत्वेन असिद्धवदत्राभादित्यस्य अत्र अप्रसक्तिरेव अतः सा शंका अपि अत्र न कार्या इत्येव लिखितम् इदं ह्यः इव वर्णितम् अग्रे तृज्वत् क्रोष्टुः किं नावगतम् अत्र यथा इदानीम् आचार्यैरुक्तं तत्र निष्ठाप्रत्ययः तस्य वकारस्य एवं असिद्धत्वेन ककारस्य च असिद्धत्वेन तकारः अस्ति इति मत्वा तिशब्दत्वं दृष्ट्वा त्य इति यणिकृते उत्वं भवति इति विचिन्त्य सः किं करोति पक्व्युः इति उदाहरणं ददाति लून्युः इतिवत् पक्व्युः इति उदाहरति परन्तु तत्र यणेव भवितुं न लून्युः इत्यत्र तु यणः संभावना अस्ति यण् भवति तत्र अतः उत्वमपि भवितुं शक्नोति इह तु यणेव न शक्नोति कुतः यण् भवितुं नार्हति संयोगपूर्वत्वात् धात्ववयवसंयोगः अस्ति तस्माद् यण् भवितुं नार्हति यङा भवितव्यम् इको यणचीत् अत्र न शक्यः यङाबाधात् तस् यङेव खलु शुष्कीयः इति यङेव यङाबाधात् अतः यणनन्तरं करणीयम् उत्वं यण एव अभावात् प्रवृत्तिं नार्हति अतः कृतयण् निर्देशेन उत्वसहितं यद्रूपं तद्दुष्टम् अतिरभसात् तैस्तु द्वयम् उक्तं पक्व्यः इत्यपि स्वीकृतं यतोहि वा इत्यस्ति ख्यत्यादिति वा प्रातः तद् उक्तं मया अत्र उभयाभावः एकं तु
आक्षेपः इति वा धात्ववयवसंयोगः नास्ति इति मत्वा न भवति परन्तु तदेव तत्र तु धातुपदद्वयं धातुपदम् आवृत्य अङ्गविशेषणमप्यस्ति धातुपदं संयोगविशेषणमप्यस्ति धातुपदं तस्माद् ईकारस्य धात्ववयवत्वमप्यपेक्षितम् उभयमस्ति इति कृत्वा अतः धातुत्वं सनाद्यन्ता धातवः इति धातुत्वम् अतः तदानीं तु संयोगपूर्वत्वादेव वार्य मध्ये कदाचित् भवन्तः गच्छेयुः इति कृत्वा तं विषयं मध्ये एतानपि योजयित्वा वक्ष्यामि तत्र पाठे परत्वादिसन्दर्भे त्रिज्वत्क्रोष्ठुः इत्यत्र अत्र एकः विषयः अस्ति यथा हल्ङ्यादिलोपः कर्तव्यो वा अथवा एङ्ग्रस्वात् सम्बुद्धेः इति वा इति प्रश्ने प्राप्ते परत्वात् एङ्ग्रस्वात् सम्बुद्धेः इत्यत्र भवद्भिः तत्र पङ्क्तिः दर्शिता योगपद्यसम्भवेपि सम्भवेपि विप्रतिषेधः इत्यभिमानेन इदम् इति योगपद्यसम्भवेपि तद् प्रकृतेप्यस्ति एकदा अत्र नान्तस्य उपधायाः दीर्घः कर्तव्यो वा सर्वनामस्थाने च सम्बुद्धौ इति अथवा अप्तृन्तृजित्यादिना दीर्घः कर्तव्यो वा इति प्रश्नः तदा अस्माभिः क्रोष्टा इति रूपसिद्धिकरणसन्दर्भे नान्तत्वादपि दीर्घः शक्यः अप्तृन्तृजित्यपि दीर्घः शक्यः प्रथमैकवचने परन्तु प्रतिपदोक्तत्वम् त्रिज्वद्भावः अस्ति इति कृत्वा तदानीम् अस्माभिः किं क्रियते परत्वात् अप्तृन्तृजित्येव दीर्घः इति स्वीक्रियते तदानीं तस्मिन् सन्दर्भे विचार्यते फलैक्यसत्त्वेपि विप्रतिषेधः इति मत्वा एतदुच्यते तर्हि फलैक्यं यदा भवति तदानीं विप्रतिषेधो नास्ति विरोधो नास्ति एकफलसाध्यत्वे विरोधो न भवति इत्याशय यथा तुल्यबलयोरेष प्रेष्यो भवति इति दृष्टान्ते नानादिक्षु च कार्ये भवतः इत्युक्ते तदानीमेव विप्रतिषेधः कर्तुमशक्यत्वात् वारिणा तृतीयैकवचन इकोची विभक्त उभय मूले इकोची विभक्तौ इति कृतं वा तर्हि आङ्गोनास्त्र्याम् इत्यत्र टाम् अत्र यथा अत्रापि तथैव तर्हि अत्र किमर्थम् अप्तृन्तृदित्येव न्याय्यं सर्वनामस्थाने च सम्बुद्धौ इति कुतः न बहुवचने इकोच विभक्तौ इति नो उभयत्रापि प्रकृतेरेव तर्हि प्रकृतेरेव नं विधीयते अतः पुरतः एकत्र प्रत्ययावयवत्वं प्रकृत्यवयत्वम् इति भेदः अस्ति चेद्वा तदा विरोधः साध्यः अत्र तु उभयथापि झलन्तत् किम् अजन्तत्वेनापि नुम् वारि इत्यस्यैव सर्वनामस्थाने परे एव बहुवचने प्रथमा बहुवचने द्वितीया बहुवचने च किम् इकोचि विभक्तौ इत्यनेन भवितव्यम् उत एतेन वा इति प्रश्नः तदेव अत्र यथा समाधीयते अप्तृन्दित्येव बलवान् प्रतिपदोक्तत्वात् अत एव त्रिज्वत् क्रोष्टुः इत्युच्यते एङ्ग्रस्वात् तदेव प्रतिपदोक्तः इति कृत्वैव एङ्ग्रस्वात् सम्बुद्धेः इति प्रवर्तते हल्यादिलोपो न
अतः एङ्ग्रस्वात् सम्बुद्धेः विप्रतिषेधे परङ्कार्यम् इत्यस्यापि अयमाशयः इति। विप्रतिषेधः यद्यपि कार्यसाम्ये भवितुं नार्हति, यथा तत्र सकृद्गतिन्यायस्य पुनः प्रसङ्गज्ञायस्य च सिद्धिसन्दर्भे तुल्यबलयोरेकः प्रेष्यो भवति, तयोः नानादिक्षु च यदा कार्यं भवति सदा अयं न करोति इति उक्तं। पर्यायेण सः एकः एव कार्यं करोति स्म। हा परस्परविरोधो नास्ति। अन्यतरस्मिन् प्रथमं कृते द्वितीये च अनन्तरं कृते अदधादित्यत्र अडागमद्वित्वयोः तद् एवं तत्र इति न स्मरामि, कण्यतेन उक्तं विरोधाभावे द्वित्वं कृत्वा पश्चात् अडागमः, अडागमं कृत्वा पश्चात् द्वित्वम् उभयतः अपि इष्टरूपं सिद्ध्यति। तादृशस्थले सत्यं, यतोहि तत्र अडागमाभावे एकाचोद्वे प्रथमस्य इत्यनेन प्रथमस्य एकाचः द्वित्वम्, अडागमे सति अजादेर्द्वितीयस्य इत्यनेन द्वितीयस्य एकाचः द्वित्वम्, उभयथापि दा इत्यस्यैव द्वित्वम्। इदमेव उदाहरणं। तथा च युगपदुभयोः प्रवृत्तिर्न सम्भवति। एकं कृत्वैव अन्यत् कर्तुं शक्यते। तथा च यौगपद्यं न सम्भवति। विप्रतिषेधः समानकार्यत्वेपि सम्भवति इत्येव शब्दरत्नकारस्य आशयः। यद्यपि अग्रे गत्वा सः यौगपद्य सम्भवेपि विप्रतिषेधः इत्यभिमानेन इदमिति अभिमानशब्दं प्रयुङ्क्ते, इदानीं तु त्रिज्वत्कोष्ठुः इत्यत्र सम्भवति इत्येव वदति। सम्पाद्य अत एव अन्यदुत्तरं ददाति। प्रतिपदोक्तत्वेन प्राबल्यात् अत्र भिन्नलक्ष्य आपत्तिः नास्ति चेत् इष्टं रूपम् उभयथापि अन्यतरस्य प्राथम्येन प्रवर्तने यदि इष्टमेव सिद्ध्यति तर्हि तत्र विप्रतिषेधः अथवा पौर्वापरिम् अनादृत्य कर्तुं शक्यते, तथापि परमेव क्रियते। अभ्यासविकारकरणसन्दर्भे यथा बाध्यबाधकभावः परित्यज्यते, रूपसिद्ध्यनुगुणं सूत्राणि प्रवर्त्यन्ते, तथा अत्र न शक्यते। विरोधाभावेपि विप्रतिषेधे परङ्कार्यमिति तु साधनीयम् इति भाति। अत्र तथा किञ्चित् लब्धम्। अभिमानः, अभिमानशब्दः किमर्थः इति केवलं योगपद्यसम्भवे विप्रतिषेधः अस्ति इति तु ज्ञायते। सम्भवः इदानीम् अत्र पङ्क्तौ पुनः लभ्यते। हा, समानम्। इतः इतौ अन्यत्रापि इति द्वयमस्ति। इदम् अग्रिमञ्च कार्यैक्ये असम्भवाभावे च विप्रतिषेधः इत्यभिमानेन इति पदम्। कार्यैक्ये असम्भवाभावे च सम्भवेत्यर्थः। अर्थः कार्यैक्ये निमित्तनाशस्य अभावे च विप्रतिषेधः इत्यभिमानेन इदम् अग्रिमञ्च, अग्रिममित्युक्ते तदेव एङ्ग्रस्वात् सम्बुद्धेः युगपदुभयोः प्रवृत्तिः सम्भवति चेदपि इत्यस्य अपेक्षया उभाभ्यां समानफलसाधकत्वेपि इति व्याख्येय। अन्य उभयोः युगपत् प्रवृत्तिस्तु न सम्भवति खलु इति अत्र शब्दरत्ने दृश्यते अग्रे पङ्क्ति। अस्तु, त्रिज्वत्क्रोष्टुः किं क्रियते अनेन सूत्रेण? तद् अतिरभसात्
हा तद्राभस्यमेव अधः लिखितं शब्दरत्ने उपसंजह्रुः उपसंजाः किं हा उपसंजह्रुः इत्यस्य उपसंहारम् अकुर्वन् इत्यर्थः जहार जह्रतुः जह्रुः हा। एवम् उपसंहारं कुर्वन्ति इत्यर्थे तदतिरभसात् यदुक्तं तद्दुष्टम् इत्याशयः तद्दौष्ट्यं किम् इत्येव अधः शब्दरत्नकारः लिखितवान् एवम् अकार तत्र शुष्कीय इत्यत्र यः अतो लोपः इत्यनेन कृतः अकारस्य लोपः सः इयङि कर्तव्ये असिद्धः इति तु न वक्तव्यं यतोहि क्विपं निमित्तीकृत्य अतो लोपः अजादिप्रत्ययं निमित्तीकृत्य इयङ् इति कृत्वा भिन्नं निमित्तीकृत्य जायमानं व्याश्रयं समानाश्रयं नास्ति अजादिप्रत्ययः सुप्रत्ययः जस् एवं हा तर्हि उकारान्ताः आरब्धाः क्रोष्टुशब्दः त्रिज्वत् क्रोष्टुः किं करोति त्रिज्वत् क्रोष्टुः इति सूत्रं त्रिज्वद्भावं करोति हा वृत्तिः का अस्ति हा क्रोष्टुशब्दः त्रिजन्तवद् रूपं लभते सर्वनामस्थाने परे तर्हि किमतिदिश्यते त्रिज्वद् रूपमतिदिश्यते किमतिदिश्यते तर्हि कः अयमतिदेशः रूपातिदेशः एवं खलु सप्त अतिदेशाः सन्ति षड्वा तेषु अतिदेशेषु अयं रूपातिदेशः भवद्भिः श्वः षण्णां वा सप्तानां वा अतिदेशानां प्रत्येकमेकैकम् उदाहरणं दृष्ट्वा आगन्तव्यं प्रत्येकम् एकैकस्य उदाहरणं दृष्ट्वा निमित्तकार्यशास्त्र तादात्म्य इत्याद्यतिदेशाः सन्ति अत्रापि उल्लिखिता अस्ति अत्र षडेव उल्लिखितं त्रिज्वत्क्रोष्टुः इत्यत्र बालमनोरमायां सप्तानामपि उल्लेखः अस्ति तत्र श्लोकः एव अस्ति तथा अस्तु त्रिज्वत्क्रोष्टुः कृश आह्वाने तस्मात् सितनि इति तुन् प्रत्यये क्रोष्टुशब्दः त्रिचितु क्रोष्ट्रशब्दः अतः त्रीणि सूत्राणि सन्ति त्रिज्वत्क्रोष्टुः स्त्रियांच विभाषा तृतीयादिष्वचि त्रीण्यपि सूत्राणि किं कुर्वन्ति त्रिज्वद्भावमेव शासयन्ति तर्हि अत्र इदानीम् एतैः किं क्रियते इति प्रश्नः पद्वन्नो सूत्रं तु पठितं तत्र किं कृतम् इदं प्रयोगनियमार्थम् इत्युक्तं नानेन आदेशः विधीयते किं क्रियते प्रयोगस्य नियमः क्रियते तद्वदिदमपि सूत्रम् इमानि त्रीण्यपि सूत्राणि प्रयोगनियमार्थानि किमर्थं क्रोष्टुशब्दः क्रोष्ट्रशब्दश्च कोशे वर्तते उभावपि शब्दौ कोशे वर्तेते शृगालवाचिनो तर्हि स्थान्यादेशयोः उभयोः कोशे दर्शनमस्ति वा नास्ति कुत्रापि अमरकोशकारो वा कश्चित् कोशकारः आदेशानां गणनं करोति वा एवं तु न परन्तु एषः क्रोष्टुशब्दः अपि कोशे अस्ति क्रोष्ट्रशब्दोऽपि कोशे अस्ति इत्युक्ते उभावपि स्तः पार्थक्येनैव तयोः प्रयोगे नियमः क्रियते सर्वनामस्थाने अयमेव तृतीयादिषु अक्षु ईदृशा व्यवस्था स्त्रियाम् ईदृशी व्यवस्था इत्येवं किं क्रियते प्रयोगस्य नियमः क्रियते स्थान्यादेशभावः नापेक्षितः इति अत्र प्रतिपाद्यते द्वावपि शृगालवाचिनो तत्र अविशेषेण द्वयोः प्रयोगे प्राप्ते अविशेषेण नाम सप्तसु अपि विभक्तिषु क्रोष्टुशब्दस्य क्रोष्ट्रशब्दस्य च प्रयोगे प्राप्ते
नियमः अनेन क्रियते। सर्वनामस्थाने स्त्रियांच त्रिजन्त एव। सर्वनामस्थाने स्त्रियांच त्रिजन्तः एव। तृतीयादिषु अक्षु अचि उभयम्। अजादौ प्रत्यये परे तुन्नन्तः त्रिजन्तश्च इति। अन्यत्र तु तुन्नन्त एव इति नियमार्थं त्रिसूत्री आरभ्यते। एवम् एतद् अवगतम्। नियमार्थमिति फलतः प्रयोग नियमार्थमित्यर्थः। फलतः यद्यपि एतेन किं स्थान्यादेशभावः एव साक्षात् पश्यामश्चेत् दृष्टः, फलतः एवं रूपाणि सिद्ध्यन्ति इति कृत्वा प्रयोगे एतेन नियमः क्रियते। फलतः प्रयोग नियमार्थमित्यर्थः। क्रोष्टुशब्दः त्रिजन्तवद् रूपं लभते इति वृत्तिः। सः कः इति वदति। क्रोष्टुः इति तुन्नन्तात् प्रथमा। क्रोष्टुशब्दः क्रोष्टुः इति त्रिज्वत् क्रोष्टुः एवं खलु सूत्रं। तर्हि क्रोष्टुः इत्यत्र तुन्नन्ताद् त्रिजन्तत्वं नास्ति, तुन्नन्तत्वम् इति स्फोरयति तावदेव। त्रिज्वदिति त्रिज्वद्रूपं त्रिजन्तवद्रूपं खलु त्रिज्वत् क्रोष्टुः। त्रिज्वद् इत्यत्र कः प्रत्ययः? वत् प्रत्ययः। इत्येकमस्ति। अनन्तरम् अपरः कः? तत्र तस्यैव इति वति। वति द्वयमस्ति। तत्र इव तस्य इव इत्यर्थेऽपि वतिर्भवति, तेन तुल्यं क्रिया चेत् वतिः इत्यपि वतिर्भवति। एवं द्वयोः संभावना अस्ति इति कृत्वैव लिखति तृतीयान्ताद् वतिः। तृतीयान्ताद् वतिर्नाम तेन तुल्यं क्रिया चेत् वतिः इति। तृतीयान्तादिति त्रिजन्तेन तुल्यं रूपं लभते इत्यर्थः। त्रिजन्तेन तृतीयान्तात् खलु, तर्हि त्रिजन्तेन तुल्यं रूपं लभते इत्यर्थः। निमित्तव्यपदेशतादात्म्य शास्त्रकार्यरूप विषयकत्वेन अतिदेशस्य षड्विधत्वेपि प्राधान्यादिह रूपमेव अतिदिश्यते। प्राधान्यात् कथं प्राधान्यं? रूपातिदेशस्य कथं प्राधान्यं? एतावन्तः अतिदेशाः सन्ति, तत्तु वृत्तौ लिखितं। रूपातिदेशः प्रधानः इति कृत्वैव त्रिज्वद् रूपं लभते इति पदं लब्धं, रूपपदं लब्धं। किमर्थं रूपातिदेशः एव कर्तव्यः इति पृष्टे प्रधानः रूपातिदेशः इत्युक्तम्। अन्यापेक्षया रूपातिदेशः प्रधानः। कथं सः प्रधानः इत्येव प्रश्नः। परमस्ति इति विप्रतिषेधे परं कार्यमिति। स तु छन्दसः सम्पादनार्थं तथा तत्र परिगणनायां कृतम्। उभयोरपि एक एव अर्थः। रूपमित्यस्य कः अर्थः? आनुपूर्य। व्याकरणप्रक्रियया किं साध्यते? व्याकरणप्रक्रियया किं साध्यते? रूपमेव खलु साध्यते। अन्ततः गत्वा स्वरूपसम्पादनमेव अस्माकं कार्यं। तर्हि अन्ततः लोके इति केवलं न, व्याकरणेपि एते सर्वे अतिदेशाः सन्ति। साक्षात् रूपातिदेशेनैव इष्टसिद्धिर्भवति चेत् निमित्तादिकमतिदिश्य तत्र पुनः कार्यं कृत्वा रूपसम्पादनापेक्षया यत्र रूपस्यैव अतिदेशः कर्तुं शक्यः तत्र रूपातिदेशः एव क्रियते। अत्र कथं रूपातिदेशः प्रधानः इति वदति अग्रे। शब्दरत्नकृत् तु वदति तत्। मूलं समाप्य गच्छामः। तच्च न पचादेः यस्य कस्यचित् त्रिजन्तवद् रूपं लभते इत्युक्तं, तर्हि पक्तृशब्दोऽपि शक्यः। कुतः क्रोष्टृशब्दः एव इति शङ्का जागृता।
त्रिजन्तत्वं तु पच धातोः तृचि अपि भवितुमर्हति इति। तच्च न पचादेः यस्य कस्यचित् किन्तु कृषेरेव। किं कारणम्? उपस्थितत्वात्। तृज्वत् क्रोष्टुः इति उक्तं। तत्रैव कृषधातुरुपस्थितः। तस्यैव तृजन्तत्वं नन्तः अस्ति तत्र। तस्मिन्नेव तृचि क्रियमाणे उपस्थितेन सह सम्बन्धः लघुभूतः जातः। तस्माद् उपस्थितत्वात्। उपस्थितत्वात् एकः हेतुर्न, कदाचित् अनुपस्थितोऽपि आदेशः कल्प्यते अस्माभिः। अग्रे अर्थतः आन्तर्याच्च क्रोष्टुशब्दस्य तुन्नन्तस्य कृषुधातोस्त्रिजन्तरूपस्य च अर्थे साम्यमस्ति। स्थान्यर्थाभिधानसमर्थस्यैव आदेशता इति नियमः। तर्हि अत एव खलु पद्वन्नो इति सूत्रे स्थानिनः लब्धाः। पद्वन्नो इति सूत्रे आदेश एव अस्ति। कः स्थानी इति पृष्टे तदर्थाभिधानसमर्थः आदेशो भवति इति कृत्वा तदनुकूला स्थानिनः कल्पिताः। तद्वद् अत्रापि आन्तर्याच्च अर्थतः आन्तर्याच्च इत्यभिप्रेत्य फलितमाह क्रोष्टुशब्दस्य स्थाने क्रोष्टृशब्दः इति। एवं वा? ततः अग्रे एकदा अप्तृन्द्रित्यत्र कञ्चित् दृष्ट्वैव पृष्ठे शब्दरत्नं पश्यामः। अप्तृन्द्रित्यत्र केन तत्र ग्रहणं किमर्थमिति प्रश्नः कृतः। अप्तृन्तृच् इत्यस्य अग्रे के सन्ति? स्वस्रादयः सन्ति। स्वस्रादयः वर्तन्ते। तर्हि तेषां स्वस्रादीनां ग्रहणं किमर्थम् इति प्रश्नः कृतः। एवं खलु व्युत्पत्तिपक्षे नियमार्थम् अव्युत्पत्तिपक्षे विध्यर्थम् इति वाक्यद्वयम् उक्तम्। कथं नियमः कृतः? उणादिनिष्पन्नानां चेत् तर्हि स्वस्रादीनामेव नप्त्रादीनामेव इति वा? नप्त्रादीनामेव। कुतः? नप्तृ इत्यत्र स एव तृजस्ति। तृन्नो वा तृज्वा अस्त्यैव, तत्र तृ अस्त्यैव। तर्हि उणादिनिष्पन्नानां चेत् तर्हि नप्त्रादीनामेव इति नियमः कृतः। तत्र इतोपि एकं योजनीयम्। उणादिनिष्पन्नानां संज्ञाभूतानां चेत् नप्त्रादीनामेव, अन्येषां न। संज्ञावाचकानां चेत् तेन धातृशब्दस्य भवति वा? धातृशब्दस्य न भवति। उद्गातृशब्दस्य भवति। कथं भवति? भाष्यप्रयोगात् भवति इति सः स्वयं लिखितवान्। तत्रैव विचारः क्रियते। अन्येषां संज्ञाशब्दानां मा भूदित्येतदर्थम् इत्यर्थः। अतः अस्माभिः नियमः कृतः। ईदृशः नियमः एतेषां ग्रहणात् एतदितरेषां कार्यं न भवति इति सिद्धम्। क्रोष्टा इति कथं? क्रोष्टृशब्दः, ततः सुप्रत्ययः, रुदुषणस्फुरदंसो नेहसाञ्च इत्यनेन गुणे प्राप्ते न ऋतोङि सर्वनामस्थानयोः इत्यनेन गुणे प्राप्ते रुदुषणस्फुरदंसो नेहसाञ्च इत्यनेन अनङि कृते क्रोष्टन्सु इति जाते किं न गृहीतम्। किं गृह्यते? हल्ङ्यादिलोपो वा अथवा दीर्घो वा? अप्तृन्द्रित्यादिना दीर्घः। दीर्घं कृत्वा ततः परं हल्ङ्यादिलोपः, ततः परं नलोपः प्रातिपदिकान्तस्य इति नलोपः। एवञ्च क्रोष्टा इति सिद्धम्। हल्ङ्यादिलोपात् परत्वात् उपधा दीर्घः। हल्ङ्यादिलोपात् परत्वादुपदा दीर्घः। प्रथमम् उपदा दीर्घः, ततः परं हल्ङ्यादिलोपः। ततः स च सर्वनामस्थाने च इत्यनेन यद्यपि लभ्यते। कः? उपधा दीर्घः यद्यपि सर्वनामस्थाने च सम्बुद्धौ इत्यनेन क्व कृतः अस्माभिः?
सखी शब्दे सखा इत्यत्र कृतः नान्तस्य उपधायाः दीर्घः यूषन् शब्देन कृतो वा न यूषन्नादेशः प्रथमैकवचने नास्ति अतः न कृतः तर्हि सर्वनामस्थाने च इत्यनेन यद्यपि लभ्यते तथापि परत्वात् अप्तृन्तृजित्येव न्याय्यः कः न्याय्यः दीर्घः न्याय्यः स च न्याय्यः सः च यद्यपि लभ्यते अथापि अनेन न्याय्यः न्याय्यः इत्यत्र यकारद्वयमस्ति धर्मपत्यर्थन्यायाद् अनपेत् अतः अवश्यं तेनैव कर्तव्यम् इत्याशयः लब्धः कृतेप्यनङि एकदेशविकृतस्य अनन्यत्वेन तृज्वत्वा तस्य इदानीं प्रश्नः कथं कर्तुं शक्यते अप्तृन्तृदि इत्यनेन सर्वनामस्थाने च सम्बुद्धौ इत्यनेनैव खलु कर्तव्यः अयं तृ अत्र नास्त्यैव अप्तृन्तृदि इत्यत्र तृ इत्यपेक्षा अस्ति इह तु तृ नास्ति नान्तः वर्तते अयम् अनङिकृते इति पृष्टे न एकदेशविकृतस्य अनन्यत्वात् तृजन्तत्वस्य व्याघातस्तु नास्ति ऋकारः नास्ति चेदपि तृजन्तत्वव्याघातो नास्ति एकदेशविकृतस्य अनन्यत्वेन तृजन्तत्वात् अन्यथा अन्यथा गुणे कृते क्रोष्टारौ इत्यत्र अनङ् न भवति यदि भवता अत्र अन्यत् सूत्रमस्ति इति विचिन्त्य सर्वनामस्थाने च सम्बुद्धौ इति क्रियते तर्हि द्विवचने द्विवचने च अप्तृन्तृ इत्यनेनैव कर्तव्यः तत्रापि गुणे कृते ऋकारान्तत्वं नास्ति क्रोष्टर् इति जातमस्ति अतः तत्र किं कार्यम् तदानीमपि तु दीर्घार्थमिदमेव सूत्रमपेक्षितम् अतः एकदेशविकृतस्य अनन्यत्वात् सर्वत्र अप्तृन्तृदित्येव दीर्घः अन्यथा गुणे कृतेपि दीर्घो न स्यादिति भावः अस्यैव शब्दरत्नं दृष्ट्वा पृष्ठे गच्छामः त्रिजन्तत्वं कर्तुं शक्यते क्रोष्टृ इति खलु ऋकारान्तत्वम् आनेयन् नास्ति त्रिजन्तत्वम् अस्तु अत्रैव संज्ञाशब्दानामिति उणादिव्युत्पन्नानामिति शेषः अतः धातृशब्दस्य दीर्घो भवत्येव धाता धातारौ धातारः इति भवत्येव अयं संज्ञाशब्दः नास्ति अयं संज्ञाशब्दः नास्ति परत्वादिति इदम् अग्रिमञ्च कार्यैक्ये असम्भवाभावे च विप्रतिषेधः इत्यभिमानेन इदमिदानीमेव उक्तम् इदम् इत्युक्ते हल्ङ्यादिलोप किं प्रकृते अप्तृन्तृ इति दीर्घः सर्वनामस्थाने च सम्बुद्धौ अग्रिमम् इत्युक्ते हल्ङ्यादिलोपः एङ्ग्रस्वात् सम्बुद्धेः इति उभयमपि अत्र उभाभ्यां प्रवृत्ताभ्यामपि फलम् एकमेव सिद्ध्यति अथापि फलैक्ये अपि विप्रतिषेधः कर्तव्यः कुतः कर्तव्यः समानकाले उभयोः प्रवृत्तिर्भवितुं नार्हति इत्येतावन्मात्रेण उभाभ्याम् एकमेव फलं सम्पाद्यते परन्तु तेन कृतं वा अनेन कृतं वा इति तु भेदो भवति इत्येतावन्मात्रेण विप्रतिषेधः साध्यः इति प्रथममुक्तम् अभिमानः इति पदमपि योजितम् अतः उत्तरान्तरं ददाति यद्वा परत्वात् परत्वात् इत्यस्य कः अर्थः विप्रतिषेधे परं कार्यमिति नार्थः उत्कृष्टत्वात् इत्यर्थः परत्वात् इत्यस्य उत्कृष्टत्वात् कथम् उत्कृष्टत्वम् अप्तृन्तृदिति प्रतिपदं विशेषणम् उच्चार्य विधीयमानत्वेन उत्कृष्टत्वम् विशेषविहितत्वेन शीघ्रोपस्थितिकत्वादित्यर्थः तर्हि परत्वं नाम अत्र उत्कृष्टत्वमिति व्याख्येते चेत् विप्रतिषेधादिकं द्रष्टव्यं नास्ति वो प्रतिपदोक्तत्वं सर्वत्र अपवादत्वं न प्रतिपदोक्तत्वं कदाचित् प्रथमोपस्थापकत्वं निरवकाशत्वेव अपवादत्वं
प्रतिपदोक्तमपि तत्रैव बाधकं यत्र निरवकाशो वर्तते। क्वचित् प्रतिपदोक्तत्वम् अवकादत्वं कुत्र कस्य विषये अपवादत्वम् उक्तं वा? शेखरे सत्यपि संभवे बाधनमिति न्यायविरोधो अत आह प्रतिपदोक्तत्वादिति प्रतिपदोक्तत्वाच्चेति अपवादत्वाच्च इत्यर्थः इति वा? तदेव वा? अतः एव प्रतिपदोक्तत्वाच्च इति अपवादत्वाच्च इत्यर्थः इति किमर्थं योजितं? तर्हि निरवकाशत्वेव योजितं। निरवकाशत्वं भवति इति कृत्वैव योजितं भाति। चिन्तनीयं पुनः, यतोहि निरवकाशत्वं तु अत्र भवितुं नार्हति। हरिशब्दे चरितार्थत्वात् निरवकाशत्वं भवितुं नार्हति। यद्यपि सर्वत्र सन्निपातपरिभाषा विरोधोऽस्ति, हरिशब्दो वा भवतु प्रकृते रमाशब्दो वा, यः कश्चित् शब्दः यत्र एङन्तः लभ्यते तत्र सर्वत्रापि सन्निपातपरिभाषा विरोधः जागर्ति। यतोहि शब्दरत्नकृन्मते से इति शब्दः नास्ति। इनासः वर्तते, से, शम्भो इत्यादि शब्दाः न सन्ति। तेषां शब्दानाम् अभावात् प्रतिपदोक्तः कश्चन एकारान्तः ओकारान्तः न लभ्यते। यद्यपि गोशब्दः अस्ति, तत्र गोतोणित् अस्ति, औकारः जातः, तत्र एकारान्तत्वं गतम्। अतः एकार ओकारवान् कश्चित् साक्षात् सिद्धशब्दः नोपलभ्यते। तर्हि तदभावात् एङ्ग्रहणस्य प्रयोजनमेव न भवति। तस्य फलं वक्तव्यमित्युक्ते सन्निपातपरिभाषाविरोधस्य अभावः सम्पादनीयः। एङ्ग्रहणं व्यर्थं सत् सन्निपातपरिभाषायाः अप्रवृत्तिं गमयति इत्येव योजनीयम्। अतः किञ्चित् चिन्तनीयम् इतोपि तद्विषये, एङ्ग्रस्वादिलोपविषये, फल्यादिलोपविषये च। एवम् एङ्ग्रहणमेव ज्ञापयति गुणात् सम्बुद्धेः। तद् इदानीं गुणात् सम्बुद्धे हरि इत्यर्थः सन्निपातपरिभाषाविरुद्धः न प्रवर्तते, क्वापि न प्रवर्तते, किमपि उदाहरणं नास्ति। गुणात् सम्बुद्धेः इति वा? शक्यं, गुणात् सम्बुद्धेः इति वक्तव्ये इति शक्यम्। अस्ति इदं बालमनोरमायामस्ति। अस्तु, प्रकृतम् अस्माकं पूर्वत्र त्यक्तः कः शब्दरत्नभागः एकः द्रष्टव्यः। कुत्र? निमित्तेत्यादि अतिदेशाः आरब्धाः। भवन्तः दृष्ट्वा आगच्छन्ति इति कृत्वा मध्ये त्यक्तवान्। तर्हि एते षड् वा सप्त वा उभयथाप्यस्ति। प्रकृते तु षडेव उपात्तम्। अर्थातिदेशः त्यक्तः। अर्थातिदेशः त्यक्तः। किमर्थं त्यक्तः इत्युक्ते अर्थातिदेशः कदा कर्तव्यः? द्वयोः भिन्नार्थकत्वे अतिदेशः कर्तव्यः। अन्यस्य अर्थः अन्यस्मिन् अतिदेष्टुं शक्यते, तस्यैव अर्थः तस्मिन्नेव अतिदेष्टुं न शक्यते। तस्मात् इदानीं क्रोष्टुशब्दे अर्थातिदेशः भवितुमेव नार्हति। अर्थातिदेशः भवितुमेव नार्हति, उभयोः शृगालवाचित्वात्। अतः किं कृतवान् मनोरमाकारः? अर्थातिदेशपदं त्यक्तवान्। भ्रमः न स्यात् इति न, सम्भावना एव नास्ति इति अर्थातिदेशस्य। भवता अर्थातिदेशः इति एकं चिन्तनीयं नास्ति, अन्यत् चिन्तनीयम्। अन्येषु सम्भावना अस्ति वा इति चिन्तनीयम्। अर्थातिदेशस्य सम्भावना एव नास्ति, अतः तत् त्यक्तम्। अन्येषु षट्सु किम् इति पृष्टे रूपातिदेशः इति निर्धारः कृतः। षट्सु पञ्च न भवन्ति इति वक्तव्यम् अस्माभिः। न शब्दाधिकारः क्रियते, न न न शब्दः न अर्थातिदेशः न क्रियते।
अतिदेशः इत्युक्ते तस्मिन् तद्बुद्धि तत्त्वाभावे अतिदेशः अर्थवदित्यस्य अतिदिष्टार्थवत्वं नास्ति खलु तत् अर्थवदिति पदस्यैव सः अर्थः वार्तिकैर्वा तर्हि अत्र इदानीं निमित्त व्यपदेश तादात्म्य शास्त्र कार्य रूप एतेषु अन्ये पञ्च न भवन्ति इति कृत्वा षष्ठमेकमेव अवशिष्टं तद्भवति इति वक्तव्यम् एवं वा शास्त्रातिदेशः कार्यातिदेशः इत्यस्य तु अत्र सम्भावना नास्ति कर्तुं शक्नुमश्चेदपि किमिति वक्तव्यं त्रिज्वत्क्रोष्टुः इति सूत्रम् शास्त्रातिदेशः इत्यस्य कः अर्थः त्रिजन्तं निमित्तीकृत्य यानि कार्याणि प्रवर्तन्ते तानि कार्याणि कर्तव्यानि इत्यर्थः शास्त्रातिदेशः इत्यस्य कः अर्थः सः अर्थः खलु तर्हि त्रिज्वत् तर्हि त्रिच् प्रत्यये सति यानि कार्याणि तानि कार्याणि अस्मिन् कर्तव्यानि इति भवति तथा सति क्रोष्टुशब्दस्य किं रूपं भवति ऋकारस्य गुणो भवति इत्युक्तं तत्र त्रिजन्तस्य गुणो भवति इति नोक्तम् ऋदृशनस्फुरद ऋदृशोङि गुणः इत्यत्र ऋकारान्तस्य गुणो भवति इत्युक्तं त्रिजन्तस्य गुणो भवति इत्युक्तं वा तदपि कर्तुं न शक्यते तर्हि यत्र त्रिचमुच्चार्य कार्यं विधीयते तदेव कार्यम् अत्र प्राप्नोति अन्यत् किमपि कार्यं भवितुं नार्हति इति दोषः अतः अपेक्षितरूपाणि भवितुं नार्हन्ति शास्त्रातिदेशः इत्युक्तेपि कार्यातिदेशः इत्युक्तेपि तदेव त्रिचि सति यानि कार्याणि तानि कार्याणि कर्तव्यानि तर्हि तानि कार्याणि इत्युक्ते कानि तानि त्रिचमुद्दिश्य विधीयमानानि कार्याणि ऋकारस्य कार्याणि तु त्रिचमुद्दिश्य न विहितानि अतः तानि तु भवितुं पुनः नार्हन्ति तर्हि तद्वयमपि कर्तुं न शक्यते तद्वयं न शक्यते अन्यत्रयम् अवशिष्टं प्रथमं किं निमित्तातिदेशः निमित्तं किं निमित्तमत्र अतिदेष्टम् अस्माभिः निमित्तं व्यपदेशः अस्तु तृतीयं दृष्ट्वा पृष्ठे आगच्छामः तादात्म्यं तादात्म्यं नाम तस्य आत्मा तदात्मा एवं खलु तदात्मतायाः भावः तादात्म्यं तर्हि तादात्म्यम् अतिदेष्टव्यम् इत्युक्ते ते अत्र अतिदेष्टव्याः तर्हि यथा अत्र उदाहरणं ददाति अत्र सुभामन्त्रिते पराङ्गवत्सरे इति पराङ्गवत् परस्य अङ्गवत् अङ्गवत् इत्युक्ते परस्य अङ्गभूत्वा तिष्ठति तस्य आत्मा भवति तर्हि तत् तादात्म्यं परस्य अङ्गं भूत्वा परस्य आत्मत्वेन तिष्ठति चेत् तदानीं तत्र तादात्म्यं त्रिज्वत्क्रोष्टुः इत्युक्ते कस्य अयम् आत्मा भूत्वा तिष्ठति कस्यापि न तस्मात् तादात्म्यादिदेशः नष्टः ततः पूर्वं व्यपदेशः व्यपदेशः इत्युक्ते व्यवहारः विशिष्टः व्यवहारः तर्हि किमत्र अस्माभिः व्यवहर्तव्यं व्यवहारः कर्तव्यः अस्ति वा अत्र कः व्यवहारः क्रियते त्रिजन्तवद् व्यवह्रियते तर्हि किं व्यवह्रियते तद् ममैव स एव प्रश्नः किं व्यवह्रियते सः तदेव वदति रूपमेव अस्ति तत् तर्हि किं व्यवह्रियते तत्र व्यपदेशवद् एकस्मिन् इत्यत्र स्फुटं प्रतिभाति किं व्यवह्रियते मुख्यव्यवहारः क्रियते कः सः मुख्यव्यवहारः अकारान्तत्वम् इति अयं मुख्यव्यवहारः केवल अकारे अकारान्तत्वं सः व्यवहारः क्रियते स तु अत्र पुनः नष्टः निमित्तं निमित्तातिदेशः क्रियते किं निमित्तम् अतिदिश्यते निमित्तानि तु स्वतः पुरतः भवन्ति अनन्तरं कार्यार्थं त्रिज्वद् अतिदिश्यते इत्युक्ते किं निमित्तम् अतिदिश्यते इति दोषः तस्मात् तानि सर्वाणि न भवितुमर्हन्ति इति एकं रूपातिदेशः प्रधानः इति द्वितीयम् इति उभाभ्यामपि हेतुभ्याम् अत्र कः अतिदेशः रूपातिदेशः क्रियते इति लिखितम् एवं तत्र शब्दरत्नकारः सर्वेषां कानिचन उदाहरणान्यपि ददाति
भवताम् आनुकूल्यं भवतु इति। परन्तु भवद्भिः साम्यं भवति। शास्त्रातिदेशः इत्यनेन तेन शास्त्रेण कार्यं, कार्यातिदेशः इत्युक्ते तेषां कार्याणां साक्षात् विधानं। निमित्तेत्यादि पूर्ववत् सनः इति कस्य अतिदेशः? निमित्तातिदेशः। पूर्ववत्, पूर्ववद् इत्युक्ते सनः पूर्वं यथा आत्मनेपदपरस्मैपदव्यवस्था तथा इदानीं तन्निमित्तम् अतिदिश्यते। आद्यन्तवत् एकस्मिन्, आद्यन्तवत् एकस्मिन् इत्यनेन व्यपदेशः, व्यवहारः पूर्वस्य अन्तावयवत्वेन परस्य आद्यवयवत्वेन व्यवहारः साध्यते, व्यवहारातिदेशः। अनन्तरं सुबामन्त्रिते पराङ्गवत्स्वरे इत्यनेन इत्यत्र तृतीयं तादात्म्यव्यपदेशः इत्याद्यत्रयस्य उदाहरणं। तत्र तृजन्तत्वरूपनिमित्तस्य तद्व्यवहारस्य वा अतिदेशे आहृत्य तृच्छब्दं समुच्चार्य विहितकार्यस्यैव आपत्तौ। एवं खलु? यदि भवन्तः तृजन्तत्ववद्व्यवहारः कर्तव्यः इति वदन्ति चेत् तृचि सति यानि कार्याणि भवन्ति तान्येव कार्याणि, तृचमुच्चार्य यानि कार्याणि विहितानि तान्येव कार्याणि प्राप्नुवन्ति इति कृत्वा विहितकार्यस्यैव आपत्तौ जसि गुण अवादेशयोः, जसि अयं क्रोष्टु उकारान्तशब्दः अस्ति, ह्रस्वस्य गुणः भवितुमर्हति अत्र। तर्हि जसि गुण अवादेशयोः तृजन्तोद्देश्यकः अप्तृन् इति दीर्घ एव स्यात् सौ औजसादिषु च अनङ्गुणौ न स्याताम्। एतदेव तदारभ्य उच्यमानं। त्रिचमुच्चार्य विधीयमानं किमस्ति कार्यम्? अप्तृञ्चिदिति दीर्घः। अनन्तरं तत्र ऋदृशोङि गुणः एवं अनंसौ ऋदृशनस्पुरुदंसो नेहसाञ्च। अत्र कुत्रापि तृचिति पदं नास्ति, तृजिति पदं नास्ति। तदभावात् किं प्रवर्तनं नार्हति? तेषां सूत्राणाम् अत्र प्रवृत्तिर्नार्हति। ऋकारान्तत्वं नास्ति, उकारान्तः अस्ति। भवता इदानीं रूपादिदेशः न क्रियमाणः खलु, स तु उकारान्तत्वेन तिष्ठति। क्रोष्टुशब्दः अन्यत् सर्वम् अतिदिश्यते चेत् ऋकारान्तत्वं न प्राप्नोति। अन्येषु पञ्चसु अपि अतिदेशेषु ऋकारान्तत्वं न प्राप्नोति। क्रोष्टुशब्दः उकारान्त एव तिष्ठति। भवता अन्ये व्यवहाराः साध्यन्ते तावदेव। दीर्घ एव स्यात् सौ औजसादिषु च अनङ्गुणौ न स्याताम्। न च उत्तरसूत्रद्वयेन सामर्थ्यात् अप्तृन् इत्यत्र क्रोष्टुग्रहणेन एव सिद्धौ आद्येनापि सामर्थ्यात् कार्यमात्रप्रवृत्तिरिति वाच्यं सामर्थ्येन रूपातिदेशस्यैव ज्ञापयितुं युक्तत्वात्। एतदेकं सूत्रमस्ति। इत उत्तरसूत्रेष्वपि कार्याणि विधातव्यानि, तान्यपि किं कुर्वन्ति? अतिदेशमेव कुर्वन्ति। अतः एषः किं पृच्छति? सर्वेषां ऋकारान्तत्वप्रयुक्तकार्याणां, तृजन्तत्वप्रयुक्तकार्याणां सर्वेषाम् अतिदेशो भवतु तद्बलात् इति पृच्छति। एतद्बलादिति एतावत् कल्पनापेक्षया अतिदेशेषु सोऽप्यन्यः अस्ति रूपातिदेशः, तमेव आदरति चेत् अन्यत् सर्वं बलात् कर्तव्यं न भवति इत्याशयः। शास्त्रकार्यातिदेशावपि न तुन्नन्तस्य आद्युदात्ततया त्रिज्वद्भावेन उकारस्य रेफरूपयणादेशेऽपि तस्य उदात्तस्थानिकयणः अभावेन उदात्तयणः हल्पूर्वादिति स्वर अनापत्तेः। स्वरविषये किञ्चित् ज्ञानमस्ति चेत् इदं बुध्यते। किं वक्तुमिष्यते? तुन् प्रत्ययः यदा भवति तदानीं निनित्यादिर्नित्यम् इति स्वरो भवति। त्रिच् प्रत्ययः भवति चेत् चितः इति स्वरो भवति। तयोर्मध्ये भेदोऽस्ति। त्रिच् भवति चेत् ऋकारः अयम् उदात्तः तिष्ठति, त्रिजन्तस्य उदात्तता विधीयते। तर्हि ऋकारस्य स्थाने किं भवति? उदात्तधर्मवत्वं भवति। यदि न तुन्नन्तः एव तिष्ठति तर्हि आद्युदात्तस्तिष्ठति। निनित्यादिर्नित्यमित्यनेन आद्युदात्तस्तिष्ठति।
आद्युदात्तश्चेद् उकारः अनुदात्तः भवति। क्रो इति उदात्तः, उकारः अनुदात्तः भवति। तर्हि उदात्तयणः हल्पूर्वाद् इत्यनेन किं क्रियते? उदात्तस्य स्थाने यः यण् इत्युच्यते। उकारस्य स्थाने क्रियते चेत् अनुदात्तस्य स्थाने भवति, ऋकारस्य स्थाने क्रियते चेत् उदात्तस्य स्थाने भवति इति भेदः सम्पद्यते। एवं खलु? अतः किं वदति? त्रिजन्तं रूपमित्युक्ते ऋकारविशिष्टं रूपमेव तत्र अतिदेष्टव्यम्। ऋकारसहितं रूपमेव अतिदेष्टव्यम्। परन्तु स्थानिवदादेशः कर्तव्यः। स्थानी कीदृशः? निनित्यादिर्नित्यमिति आद्युदात्तः। तर्हि त्रिजन्तवद् रूपं लभते चेदपि आद्युदात्तः एव भवेत्। कथम् अन्तोदात्तः भवति इति चेत् तृच् इति खलु उक्तं सूत्रे। त्रिजन्तवद् रूपं, तत्र चकारः अस्ति। त्रिजन्तः इत्यत्र तृच् चकारः अस्ति। तस्य चकारस्य किं फलं यदि पुनः आद्युदात्तः एव भवति? यदि पुनराद्युदात्तः एव भवति, चित्वकरणस्य किमपि फलं नास्ति। अतः चित्वकरणात् अन्तोदात्तत्वं सम्भवति। अतः किञ्चित् स्वरविषये ज्ञानमस्ति चेत् एतद् वाक्यं बुध्यते। किमस्ति? शास्त्रकार्यातिदेशावपि न तुन्नन्तस्य आद्युदात्ततया त्रिज्वद्भावेन उकारस्य रूप रेफरूपयणादेशे अपि तस्य उदात्तस्थानिकयणः अभावेन। एवं खलु? कस्य स्थाने अयं यण् जातः? अनुदात्तस्य स्थाने जातः। उकारस्य स्थाने रेफादेशः क्रियते चेदपि कार्यातिदेशः इष्यते। कार्यं किम्? उकारस्य ऋकारवत् कार्यं। किं कार्यं क्रियते? रेफादेशः क्रियते इति स्वीकुर्मः। तर्हि रेफ एव आदिश्यते चेदपि आदेशानन्तरम् अयं धर्मस्तु नागच्छति यत् उदात्तयणः हल्पूर्वात्। उदात्तस्य स्थाने यण् जातः इति तु वक्तुं न शक्यते, यतोहि सः उकारः अनुदात्तः। त्रिजन्तः भवति चेत् चित्वाद् ऋकारः उदात्तः अस्ति, तस्य स्थाने रेफादेशे सति उदात्तस्य स्थाने यण् जातः। अतः उदात्तयणो हल्पूर्वाद् इति सूत्रस्य प्रसक्तियोग्यता भवति इति। अतः उदात्तयणो हल्पूर्वाद् इति स्वर अनापत्तेः। अर्थादेशस्तु तदेव। किमर्थं सप्तमः अत्र न योजितः दीक्षितेन्द्रेण? षष्ठ एव किमर्थम् उक्तम् इति इदानीं वदति। अर्थातिदेशस्तु असम्भवी। कुतः? तयोः ऐक्यस्य स्वतः एव सत्त्वाच्च। एवं खलु? अर्थभेदे खलु अतिदेशः कर्तव्यः। अर्थभेद एव नास्ति चेत् असिद्धत्वं किम्? अतिदेशः कथं वा कर्तव्यः? अतः अत्र अतिदेशस्य अर्थातिदेशस्य असम्भवः एव। षड्विधत्वेपि इत्युक्तं। षड्विधाः दर्शिताः। अर्थातिदेशासम्भवं मत्वा इदम्। अतः षड्विधम्, अन्यथा सप्तविधम्। युक्त्यन्तरमाह प्राधान्यादिति रूपमिति। युक्त्यन्तरमित्युक्ते षड्विधत्वेपि प्राधान्यादिह रूपमेव अतिदिश्यते। रूपमिति तच्च त्रिज्वत् इत्यत्र त्रिज्वत् क्रोष्टुः इत्यत्र कथं किं रूपम् अतिदिश्यते? पत्रादिरूपं कथं नातिदिश्यते इति इतोपि स्फुटं करोति शब्दरत्नकृत्। त्रिज्वद् इत्यत्र के वर्णाः दृष्टाः? तकारः, ऋकारः, चकारवैशिष्ट्यञ्च इति त्रिकं दृष्टम्। अतः अतिदेशोऽपि तादृशः एव भवति इत्याशयः। अतः दर्शयति किं? तच्च त्रिज्वदित्यत्र ऋकारस्य उपस्थित्या। एवं खलु? त्रि इत्यत्र ऋकारः उपस्थितः अस्ति। तर्हि ऋकारस्य उपस्थित्या तद्विशिष्टं तादृश ऋकार। पश्यन्तु, क्रोष्टुशब्दे तकारपर्यन्तम् अस्त्यैव पूर्वम्। आनेतव्यं किमस्ति? उकारस्य स्थाने ऋकारः। अन्यत् सर्वम् अस्त्यैव पूर्वमेव उपस्थितम्। अतः तथा व्याख्यानं करोति। तच्च त्रिज्वदित्यत्र ऋकारस्य उपस्थित्या, त्रिज्वदिति पदे ऋकारस्य उपस्थित्या तद्विशिष्टं ऋकारविशिष्टं किं? क्रोष्ट्र इति। तच्च त्रिज्वदिति चकारोच्चारणसामर्थ्यात् अन्तोदात्तस्वरविशिष्टम्। एवं खलु? त्रिज्वदित्यत्र चकारोच्चारणस्य चितः इति स्वरः प्रयोजनम्।
अतः अन्तोदात्तस्वरविशिष्टमिति ऋकारस्य उदात्तत्वात् उदात्तयणः हल्पूर्वादिति स्वरसिद्धिः इति। एतदेव पूर्वमपि व्याख्यातम् इति एतावत्पर्यन्तं जातम्। इतः ऊर्ध्वं रात्सस्य इत्यस्ति, तत् श्वः पठामः।